हरि ओं प्रियाः छात्राः, हार्दं स्वागतम्। वयं सर्वे भारतदेशे निवसामः। अस्माकं संस्कृतिः प्राचीनतमा अस्ति। एषा एव भारतीया संस्कृतिः। वेदादिषु रामायण महाभारतेषु या संस्कृतिः उक्ता अस्ति तां संस्कृतिं वयम् अनुसरामः। संस्कृतीनां विचारे बहुषु ग्रन्थेषु बहवः उपदेशाः सन्ति। उत्तमानि वचनानि अपि सन्ति। तानि एव सुभाषितानि। बहूनां सुभाषितानाम् अध्ययनेन स्मरणेन वयं ज्ञानिनः भविष्यामः। तादृशेषु उत्तमेषु सुभाषितेषु अन्यतमम् अस्ति वसुधैव कुटुम्बकम् इति। एषा भावना जगत्येव प्रसिद्धा अस्ति। सप्तमः पाठः वसुधैव कुटुम्बकम् इति पाठे वयं सर्वेपि एककुटुम्बस्य सदस्याः। सम्पूर्णा वसुधा अथवा भूमिः एव अस्माकं कुटुम्बं भवति इति विचारः अस्मिन् पाठे अस्ति। एनं पाठं पठित्वा विवरणं करिष्यामि, सर्वे जानन्तु। सप्तमः पाठः वसुधैव कुटुम्बकम्। वसुधा एव वसुधैव वृद्धिसन्धिः। वसुधैव कुटुम्बकम्। वसुधा नाम भूमिः, धरा, धरित्री, धरणी, भूमिः। एतानि पर्यायपदानि सन्ति। कुटुम्बकम् अस्माकं संसारः। मानवस्य स्वाभाविकी चेष्टा परहितचिन्तनम् अस्ति। सः स्वप्राणान् तृणीकृत्य जनानां सेवां करोति। अस्माकं पुण्यभूमिः, त्यागभूमिः, वीरभूमिः भारतवर्षं बहुजनहिताय, बहुजनस्य सुखाय महदुद्देश्ये सदा निरतमस्ति। भारतीयेषु वसुधैव कुटुम्बकस्य भावना दृढा अस्ति। परोपकार निस्वार्थपर भारतदेशे अनेके महापुरुषाः जन्म लब्ध्वा देशसेवाम् अकुर्वन्। भूप्रियाः छात्राः, पाठस्य विवरणं करिष्यामि। मानवस्य स्वाभाविकी चेष्टा, मानवस्य, मनुष्यस्य स्वाभाविकी, नैसर्गिकी नाम जन्मतः यः गुणः भवति सः परहितचिन्तनम् अस्ति। अन्येषां कृते हितचिन्तनम्, अन्येपि सुखिनः भवन्तु, सर्वे जनाः सुखिनो भवन्तु इति भावना अस्ति। स्वभावात् एव एषा भावना भवेत्। सः स्वप्राणान् तृणीकृत्य जनानां सेवां करोति। यस्य समीपे उत्तमं मनः भवति सः एव मानवः इति वक्तुं शक्नुमः। यः मानवः स्वीयजीवं तृणीकृत्य, प्राणान् तृणीकृत्य अन्येषां सेवां करोति, अन्येषां जनानां सेवां सत्कार्यं करोति, नाम ये श्रेष्ठाः भवन्ति तेषां सेवां करोति। अस्माकं पुण्यभूमिः, त्यागभूमिः, वीरभूमिः भारतवर्षम् अस्माकं भूमिः अस्ति। भारतभूमिः। भारतभूमिः किमिति प्रसिद्धा? पुण्यभूमिः, त्यागभूमिः, वीरभूमिः इत्यादि। पुण्यतमा भूमिः अस्ति। पुण्यभूभागप्रदेशः अत्र अस्ति। पुण्यं सम्पादयितुं देशविदेशेभ्यः जनाः भारतम् आगच्छन्ति। त्यागभूमिः, ये त्यागं कृतवन्तः तादृशजनानां भूमिः अस्ति। त्यागगुणविशिष्टा भूमिः एषा भूमिः भारतभूमिः। वीरभूमिः, बहूनां वीराणां जन्मभूमिः अस्ति। शूराः, धीराः बहवः जनाः अत्र आसन्। अतः पुण्यभूमिः, त्यागभूमिः, वीरभूमिः इति भारतभूमिः प्रसिद्धा अस्ति। भारतवर्षं, वर्षं नाम देशः अथवा राष्ट्रं, भारतराष्ट्रं बहुजनहिताय, बहुजनस्य सुखाय महदुद्देश्ये सदा निरतमस्ति। भारतवर्षं कुत्र निरतमस्ति इत्युक्ते बहुजनसुखाय, बहुजनहिताय, सर्वेषां कृते सुखं भवतु, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः,
सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् इति श्लोकं भवन्तः जानन्त्येव। सर्वेषां कृते हितं सन्तोषः भवेत् इति अत्र आशा अस्ति। बहुजनस्य सुखाय अनेकेषां जनानां कृते सुखं भवेत्। केवलम् एकस्य वा द्वयोर्वा सुखं न, अनेकेषां जनानां कृते सुखं भवेत् इति एतादृश महत् उद्देश्यम् अस्माकं लक्ष्यं तथा एव अस्ति। अस्माकम् उद्देश्यं तथा एव अस्ति। महत् उद्देश्यं, श्रेष्ठतरम् उद्देश्यमस्ति। सर्वे सुखिनः भवन्तु इति एतादृश्यां भावनायां निरता अस्ति भारतभूमिः। भारतीयजनेषु वसुधैव कुटुम्बकस्य भावना दृढा अस्ति। अत्र ये जनाः वसन्ति भारतदेशे ते सर्वे भारतीयाः। भारतीयानां जनानां भावना कीदृशी अस्ति इत्युक्ते दृढा अस्ति। का भावना? वसुधैव कुटुम्बकं, समस्ता भूमिः एव एककुटुम्बत्वं भवेत् इति भारतीयानां या भावना अस्ति सा अतीव दृढा अस्ति। परोपकार निस्वार्थपर भारतदेशे अनेके महापुरुषाः जन्म लब्ध्वा देशसेवाम् अकुर्वन्। एतस्मिन् श्रेष्ठे देशे भारतदेशे परोपकार गुणयुक्ताः निस्वार्थपर जनाः बहवः आसन्। अतः एव एतस्य देशस्य संस्कृतिः तथा अस्ति। भारतदेशः परोपकारार्थमेव सदा निरतः। एवं निस्वार्थपर भावनां प्रकटीकर्तुं, नीतिं द्योतयितुं, प्रकाशयितुं भारतदेशः सदा निरतः भवति। अत्र अनेके महापुरुषाः, बहवः श्रेष्ठजनाः जन्म लब्ध्वा, जन्म जननं प्राप्य लब्ध्वा देशसेवाम् अकुर्वन्, भारतमातुः सेवां सर्वे कृतवन्तः। तादृश श्रेष्ठजनाः अस्मिन् भारतदेशे इति एतस्य गद्यभागस्य अर्थः अस्ति। अत्र अग्रे पठामि। सज्जनानां जीवनं परहिताय भवति। विशालहृदयाः एते महापुरुषाः सकलविश्वं स्वकुटुम्बं मन्यमानाः नीतिमार्गं कदापि न त्यजन्ति। ते आर्तजनानां सेवायां सदा निरताः भवन्ति। अपकारे कृतेपि साधुव्यवहारम् आचरन्ति। पश्यन्तु, सज्जनानां जीवनं कथं भवति, किमर्थं भवति? परहितार्थमेव भवति। अन्येषां हितं कर्तुम्, अन्येषां कृते उत्तम व्यवहारं दर्शयितुमेव तेषां जीवनं भवति। सज्जनानां, श्रेष्ठजनानां जीवनं जीवितं परहिताय, अन्येषां सुखाय भवति। विशालहृदयाः एते महापुरुषाः विशालहृदयाः भवन्ति। अतीव विस्तृतचिन्तनं भवति तेषां मनः विस्तृतं भवति। तादृशजनाः, विशालचित्ताः महापुरुषाः, श्रेष्ठजनाः सकलविश्वं, समस्तं विश्वमपि, सम्पूर्णां भूमिं, भूमातरं स्वकुटुम्बं मन्यमानाः, स्वीय आत्मनः कुटुम्बः इति चिन्तयित्वा तादृश चिन्तनयुक्ताः भवन्ति। नीतिमार्गं कदापि न त्यजन्ति। नीतेः मार्गं, नीतिमार्गं, सन्मार्गं, सदाचारं न कदापि न त्यजन्ति, त्यागं न कुर्वन्ति। नाम सदापि ते उत्तममार्गे गच्छन्ति, अन्यान् उपदिशन्ति, प्रेरेपयन्ति। एते महाजनाः, महापुरुषाः। पुनश्च ते आर्तजनानां सेवायां सदा निरताः भवन्ति। उत्तमपुरुषाः कस्यां सेवायां अथवा कीदृश्यां सेवायां निरताः भवन्ति? आर्तजनानां सेवायां निरताः भवन्ति। तेषां स्वाभाविकी चेष्टा अस्ति, तेषां कर्तव्यमस्ति। ते सदापि दुःखितजनानां, पीडितजनानां सेवायां निरताः भवन्ति श्रेष्ठजनाः। अपकारे कृतेपि साधुव्यवहारम् आचरन्ति। वयं सामान्यजनाः वयं किं कुर्मः? यः कोऽपि अस्मान् उद्दिश्य अपकारं करोति, दुर्वचनानि वदति, वयमपि तथा व्यवहारं कुर्मः। प्रतिस्पन्दनरूपेण, प्रतिकाररूपेण तथा कुर्मः। किन्तु श्रेष्ठजनाः तथा न कुर्वन्ति। अपकारे कृते अपि ते अपकारं न प्रतिकुर्वन्ति, उपकारमेव कुर्वन्ति। तथा भवति साधुजनानां व्यवहारः। सर्वेषु धार्मिकग्रन्थेषु कथितं
ಸರ್ವಭೂತಹಿತ ಸಂಪಾದನೆ ಏವ ಮಾನವ ಜೀವನಸ್ಯ ಸಾಫಲ್ಯಂ ಇತಿ ವಿಶ್ವಬಂಧುತ್ವ ಭಾವನಾ ದೃಶ್ಯತೆ ಹಿತೋಪದೇಶಸ್ಯ ಅಸ್ಮಿನ್ ಶ್ಲೋಕೆ. ಭೋ ಛಾತ್ರಾಃ, ಸರ್ವೇಷು ಧಾರ್ಮಿಕ ಗ್ರಂಥೇಷು ಅಸ್ಮಾಕಂ ಧಾರ್ಮಿಕ ಗ್ರಂಥಾಃ ಬಹವಃ ಸಂತಿ. ರಾಮಾಯಣ ಮಹಾಭಾರತಾದಾರಭ್ಯ ಬಹವಃ ಗ್ರಂಥಾಃ ರಚಿತಾಃ ಲಿಖಿತಾಃ ಮಹಾಪುರುಷೈಃ ಕವಿಭಿಃ ಋಷಿಭಿಃ ಚ. ತೇಷು ಗ್ರಂಥೇಷು ಉಕ್ತಮಸ್ತಿ ಕಥಿತಮಸ್ತಿ ಸರ್ವಭೂತ ಹಿತ ಸಂಪಾದನೆ ಏವ ಮಾನವ ಜೀವನಸ್ಯ ಸಾಫಲ್ಯಂ. ತರ್ಹಿ ಮನುಷ್ಯ ಜೀವನಸ್ಯ ಸಾಫಲ್ಯಂ ಅಥವಾ ಸಫಲತಾ ಕುತ್ರ ಅಸ್ತಿ ಇತ್ಯುಕ್ತೆ ಸರ್ವೇಷಾಂ ಭೂತಾನಾಂ ಹಿತಚಿಂತನಂ ಹಿತಸಂಪಾದನಂ ಯಥಾ ಸರ್ವಾಣಿ ಭೂತಾನಿ ಅಥವಾ ಸರ್ವೇ ಪ್ರಾಣಿನಃ ಪಶು ಪಕ್ಷಿಣಃ ಕೀಟಾಃ ಜಂತವಃ ಸುಖೇನ ಜೀವಂತಿ ಪಂಚಭೂತಾನಿ ಅಪಿ ಶುದ್ಧ ರೂಪೇಣ ಭವತಿ ತಥಾ ಏವ ಅಸ್ಮಾಕಂ ವ್ಯವಹಾರಃ ಭವೇತ್. ಏತದೇವ ಸರ್ವೇಷು ಧಾರ್ಮಿಕ ಗ್ರಂಥೇಷು ಕಥಿತಮಸ್ತಿ. ವಿಶ್ವಬಂಧುತ್ವ ಭಾವನಾ ದೃಶ್ಯತೆ ಹಿತೋಪದೇಶಸ್ಯ ಅಸ್ಮಿನ್ ಗ್ರಂಥೆ. ಛಾತ್ರಾಃ, ಹಿತೋಪದೇಶಃ ಇತಿ ಗ್ರಂಥಃ ವಿರಚಿತಃ ನಾರಾಯಣ ಪಂಡಿತೇನ. ನಾರಾಯಣ ಪಂಡಿತಃ ಇತಿ ಕವಿಃ ಆಸೀತ್. ಸಹ ಹಿತೋಪದೇಶಂ ಲಿಖಿತವಾನ್ ಅಥವಾ ರಚಿತವಾನ್ ಅಸ್ತಿ. ತತ್ರ ವಿಶ್ವಬಂಧುತ್ವ ಭಾವನಾ ದೃಶ್ಯತೆ ಏಕಸ್ಮಿನ್ ಶ್ಲೋಕೆ. ಸರ್ವೇಪಿ ಜನಾಃ ವಿಶ್ವೇ ಯೇ ಜನಾಃ ಭವಂತಿ ಸರ್ವೇಪಿ ಅಸ್ಮಾಕಂ ಬಾಂಧವಾಃ ಬಂಧುಜನಾಃ ಆತ್ಮೀಯಾಃ ಇತಿ ಭಾವನಾ ದೃಶ್ಯತೆ ಅಸ್ಮಿನ್ ಶ್ಲೋಕೆ ಏತಸ್ಮಿನ್ ಶ್ಲೋಕೆ. ಶ್ಲೋಕಃ ಹಿತೋಪದೇಶಃ ಇತಿ ಗ್ರಂಥೆ ಅಸ್ತಿ. ಹಿತೋಪದೇಶಸ್ಯ ರಚಯಿತಾ ನಾರಾಯಣ ಪಂಡಿತಃ. ಅಯಂ ನಿಜಃ ಪರೋ ವೇತ್ತಿ ಗಣನಾ ಲಘುಚೇತಸಾಂ ಉದಾರಚರಿತಾನಾಂತು ವಸುಧೈವ ಕುಟುಂಬಕಂ. ಕೀದೃಶಿ ಉತ್ತಮ ಭಾವನಾ ಅಸ್ತಿ. ಅಯಂ ನಿಜಃ ಪರಃ ವಾ ಇತಿ ಗಣನಾ ಲಘುಚೇತಸಾಂ ಭವತಿ. ಯೇ ನೀಚಾಃ ಭವಂತಿ, ದುಷ್ಟಪ್ರವೃತ್ತಿಜನಾಃ ಭವಂತಿ ಅಥವಾ ಮೂರ್ಖಾಃ ಭವಂತಿ ತೇಷಾಂ ಸದಾಪಿ ಚಿಂತನಂ ಭವತಿ, ವ್ಯವಹಾರ ಭವತಿ. ಏಷಃ ಮಮ ಸಂಬಂಧೀ ಅಸ್ತಿ, ಸಹ ಅನ್ಯಃ ಅಸ್ತಿ. ಅಯಂ ನಿಜಃ ಮಮ ಸಂಬಂಧೀ ಜನಃ ಅಸ್ತಿ, ಸಹ ಪರಃ ಅನ್ಯಃ ಅಸ್ತಿ. ಏವಂ ಯೇ ಜನಾಃ ಗಣನಾಂ ಕುರ್ವಂತಿ ವಿಭಾಗಂ ಕುರ್ವಂತಿ ತೇ ಮೂಢಮತಯಃ ತೇ ಲಘುಚೇತಸಃ ಭವಂತಿ, ಅರ್ಥಾತ್ ಮೂರ್ಖಾಃ ಭವಂತಿ ಇತ್ಯರ್ಥಃ. ಉದಾರಚರಿತಾನಾಂತು ವಸುದೈವ ಕುಟುಂಬಕಂ ನಾಮ ಯೇಷಾಂ ಚರಿತಂ ಉದಾರರೂಪೇಣ ಭವತಿ ಅಥವಾ ಉದಾರಮನಸ್ಕಾಃ ಯೇ ಭವಂತಿ ಸಜ್ಜನಾಃ ಭವಂತಿ ತೇಷಾಂ ಸ್ವಭಾವಃ ಅಥವಾ ತೇಷಾಂ ಚಿಂತನಂತೋ ಸಂಪೂರ್ಣ ಭೂಮಿಃ ಏವ ಏಕಕುಟುಂಬಃ ರೂಪೇಣ ಭವೇತ್ ಇತಿ ಸಜ್ಜನಾನಾಂ ವ್ಯವಹಾರಃ ಭವತಿ. ಅಯಂ ಶ್ಲೋಕಃ ಹಿತೋಪದೇಶೆ ಅಸ್ತಿ. ಯೇ ಲಘುಚೇತಸಃ ಭವಂತಿ ತೇ ಗಣನಾಂ ಕುರ್ವಂತಿ ನಿಜಃ ಪರಃ ಆತ್ಮನಃ ಪರಕೀಯಃ ಇತ್ಯಾದಿ, ಕಿಂತು ಶ್ರೇಷ್ಠಜನಾಃ ಉದಾರರೂಪೇಣ ವ್ಯವಹರಂತಿ ಇತಿ ಭಾವಾರ್ಥಃ. ವಯಂ ಸರ್ವೇ ಪರಮಾತ್ಮನಃ ಸಂತಾನಂ ಅಸ್ಮಾಕಂ ಸರ್ವೇಷಾಂ ಹೃದಯೇಷು ಏಕತ್ವಭಾವನಾ ಸ್ಯಾತ್. ಇದಂ ಮಮ ಇದಂ ಪರಸ್ಯ ಇದಂ ಇತಿ ಸಂಕುಚಿತ ಮನೋಭಾವಃ ಮಾಸ್ತು. ಸರ್ವೇಷಾಂ ಕಲ್ಯಾಣ ಭಾವನಾಯಾಃ ಕಾರಣಾತ್ ಅತೀವ ಆದರ ಭಾವನೆಯ ಸ್ಮರ್ಯಂತೆ ರಾಮಕೃಷ್ಣಃ ಬುದ್ಧಃ ಈಶೋ ಪೈಗಂಬರಃ ಆದಯಃ ಅನೇಕೆ ಮಹಾಪುರುಷಾಃ. ಭೋ ಛಾತ್ರಾಃ, ವಯಂ ಸರ್ವೇ ಪರಮಾತ್ಮನಃ ಸಂತಾನಂ. ಯಃ ಪರಮಾತ್ಮ ಅಸ್ತಿ ಸರ್ವತ್ರ ವ್ಯಾಪೃತಃ ಸರ್ವತ್ರ ಯಃ ವರ್ತತೆ ಸಹ ಪರಮಾತ್ಮ ಅಸ್ತಿ, ಶ್ರೇಷ್ಠಃ ಆತ್ಮ ಅಸ್ತಿ. ಪರಮಾತ್ಮನಃ ಅಂಶಭೂತಾಃ ವಯಂ ತಸ್ಯ ಏವ ಸಂತಾನಂ ಅಪತ್ಯಾನಿ ಸ್ಮಃ. ಪರಮಾತ್ಮನ ಸಂತಾನಂ ವಯಂ ಸರ್ವೇ ಸ್ಮಃ. ಅಸ್ಮಾಕಂ ಸರ್ವೇಷಾಂ ಹೃದಯೇಷು ಏಕತ್ವಭಾವನಾ ಸ್ಯಾತ್. ಸರ್ವೇಪಿ ಪರಮಾತ್ಮನಃ ಅಂಶಭೂತಾಃ ಏವ ಖಲು. ಮಹತಿ ಶಕ್ತಿಃ ಅಸ್ತಿ, ತಸ್ಯಾಃ ಶಕ್ತೇಃ ಅಂಶಃ ಅಸ್ತಿ ಜೀವಾತ್ಮ. ತರ್ಹಿ ವಯಂ ಸರ್ವೇ ಜೀವಾತ್ಮಭೂತಾಃ ಪರಮಾತ್ಮನಃ ಅಂಶಾಃ ಏವ ಖಲು. ಅಸ್ಮಾಕಂ ಹೃದಯೇ ಏಕತ್ವಭಾವನಾ ಸ್ಯಾತ್. ವಯಂ ಸರ್ವೇ ಏಕೀಭೂತಾಃ ಇತಿ ಭಾವನಾ ಸ್ಯಾತ್. ಇದಂ ಮಮ ಇದಂ ಪರಸ್ಯ ಇತಿ ಸಂಕುಚಿತಃ ಮನೋಭಾವಃ ಮಾಸ್ತು. ಕೃಪಯಾ ಏತಾದೃಶಿ ಭಾವನಾ. ಕೀದೃಶಿ ಭಾವನಾ? ಏಷಃ ಮಮ, ಸಹ ತ್ವದೀಯಃ, ಮದೀಯಃ, ಅನ್ಯದೀಯಃ, ಪರಃ ಇತ್ಯಾದಿ ಭಾವನಾ ಮಾಸ್ತು. ಸಂಕುಚಿತ ಭಾವನಾ ಮಾಸ್ತು, ನ ಭವೇತ್ ಇತ್ಯರ್ಥ.
सर्वेषां कल्याणभावनायाः कारणात् अतीव आदरभावनया स्मर्यन्ते। केचन भारतदेशे महापुरुषाः आसन् खलु, ते किमर्थम् अधुनापि अद्यापि स्मर्यन्ते? किमर्थं जनाः तान् पुनः पुनः स्मरन्ति इत्युक्ते तेषां गुणाः एव तत्र कारणम्। ते उदारभावनया युक्ताः आसन्। सर्वेषां मङ्गलार्थं, शुभार्थं, शुभकामनया ते अतीव उत्तमकार्याणि कृतवन्तः, उपतेजादिकं कृतवन्तः। ते अतीव आदरभावनया गौरवेण स्मर्यन्ते। एते जनाः महाजनाः। एते रामकृष्णः परमहंसः, बुद्धः, येशुः, पैगम्बरः इत्यादयः बहवः जनाः सन्ति। अनेके महापुरुषाः किमर्थं स्मर्यन्ते? ते स्वीय उदारचारित्र्येण अथवा कल्याणभावनया सर्वेषां कल्याणं भवतु, सर्वेषां मङ्गलं भवतु इति भावनया व्यवहारं कृतवन्तः, जनान् बोधितवन्तः, जनान् प्रेरितवन्तः। अतः अधुनापि ते स्मर्यन्ते। यस्य केवला स्वार्थबुद्धिः सः राक्षसः इव आचरति। एतेषां जनानां जीवनस्य लक्ष्यं स्वार्थसाधनम्। तेषां जीवनोद्देश्यं सुखमयं जीवनं, मनोरञ्जनं, स्वार्थहितचिन्तनं च। ममकारः अहङ्कारश्च सर्वत्र अधुना दृश्येते। प्रकृतेः पञ्चभूतानि विश्वकल्याणार्थं सन्ति। एतानि सर्वदा परोपकारे एव निरतानि सन्ति। स्वार्थभावनायाः लवलेशमपि न दृश्यते। प्रकृतेः उदारता अस्मिन् श्लोके स्पष्टा भवति। यस्य केवला स्वार्थबुद्धिः, यः केवलं स्वार्थचिन्तनं करोति, सदापि मम वस्तूनि अथवा मम कुटुम्बम् एव सुखी कुटुम्बं भवेत्, अन्येषां मास्तु इति सः सदापि स्वार्थहितचिन्तनं करोति, सः राक्षसः इव भवति। राक्षसबुद्धिः भवति, तस्य दुष्टबुद्धिः भवति, दैत्यानां बुद्धिः भवति। एतेषां जनानां जीवनस्य लक्ष्यं, तर्हि ये स्वार्थबुद्धियुक्ताः भवन्ति तेषां मनुष्याणां जीवनस्य, जीवितस्य लक्ष्यं, परमोद्देश्यं, चरमम् उद्देश्यं किमस्ति? स्वार्थसाधनं, स्वस्य अर्थस्य, स्वस्य धनस्य, सम्पदः साधनं भवति। केवलं स्वार्थसाधने निरताः भवन्ति तादृशजनाः। तेषां जीवनस्य उद्देश्यं सुखमयं जीवनं। तादृशजनाः केवलं सुखम् अधिगन्तुम् इच्छन्ति। जीवनं सुखमयं भवेत्, अतीव सुखमयं भवेत् इति ते इच्छन्ति। पुनः तेषां जीवनं मनोरञ्जनं, स्वार्थहितचिन्तनमेव भवति। तेषां कृते सदापि विनोदः भवेत्, अन्येषां कृते दुःखं भवतु, चिन्ता नास्ति। स्वार्थचिन्तनं केवलम् अहं सन्तुष्टः भवेयम्, अन्ये दुःखिताः भवन्तु, चिन्ता नास्ति। तादृश चिन्तनं कुर्वन्ति एते स्वार्थपराः जनाः। मनोरञ्जनम्, आनन्ददायकं किमपि स्वार्थं चिन्तनं कुर्वन्ति। ममकारः अहङ्कारश्च सर्वत्र अधुना दृश्येते। छात्राः, अधुना कीदृशः समयः आगतः चिन्तयन्तु। सर्वत्र ममकारः, एतन्मम, एतन्मम, एतन्मम इति ममकारः अस्ति। अहङ्कारः, सर्वम् अहं करोमि, अहं करोमि, अहं करोमि एतादृशी भावना। एतौ द्वौ, ममकारः अहङ्कारश्च, सर्वत्र दृश्येते। अधुना सर्वत्र वयं द्रष्टुं शक्नुमः। एतादृशजनाः एव सन्ति। ईदृशी एव भावना सर्वत्र अस्ति। स्वार्थचिन्तनायुक्ता भावना अस्ति। प्रकृतेः पञ्चभूतानि विश्वकल्याणार्थं सन्ति। वयं जानीमः, पृथिवी, अप्, तेजः, वायुः, आकाशः इति पञ्चभूतानि यानि सृष्टौ सन्ति, परमात्मनः सृष्टिकार्ये एतानि पञ्चभूतानि अत्र अस्माकं कृते साहाय्यं कर्तुं सन्त्येव। विश्वकल्याणार्थमेव, जगतः मङ्गलार्थमेव एतानि सन्ति। एतानि सर्वदा परोपकारेव निरतानि सन्ति। पश्यन्तु, भूमिः सदापि परोपकारं करोति, अथवा नदी अपि सदापि परोपकारं करोति, अग्निः अपि परोपकारं करोति। स्वार्थहितचिन्तनं न दर्शयन्ति एतानि पञ्चभूतानि, परोपकारे एव निरतानि भवन्ति। स्वार्थभावनायाः लवलेशमपि अत्र न दृश्यते। किञ्चित् एकः अणुरूपः अंशः अपि स्वार्थचिन्तनरूपः नास्ति अत्र एतेषु पञ्चभूतेषु। लवलेशः नाम बिन्दुरूपः, किञ्चिदपि तादृश स्वार्थभावना अत्र न दृश्यते।
प्रकृतेः उदारता अस्मिन् श्लोके स्पष्टा अस्ति। कश्चन श्लोकं विरचितवान्। अत्र प्रकृतेः निसर्गस्य उदारता दृश्यते। परिसरस्य उदारता कथमस्ति, परिसरे उदारतां कथं पश्यामः वयं, नाम अस्मान् परितः यानि सन्ति तानि सर्वाणि परोपकारार्थमेव सन्ति इति वयं जानीमः। परोपकाराय फलन्ति वृक्षाः, परोपकाराय वहन्ति नद्यः, परोपकाराय दुहन्ति गावः, परोपकारार्थमिदं शरीरम्। बहु सुन्दरः श्लोकः। अत्र अयं विचारः अस्ति, वृक्षाः परोपकाराय फलन्ति। वृक्षाः किमर्थं फलन्ति अथवा कस्मै फलन्ति इत्युक्ते परोपकाराय फलन्ति। अन्येषां कृते फलानि दातुं वृक्षाः आतपे, स्वयं आतपे तिष्ठन्ति, फलानि अपि यच्छन्ति। परोपकाराय वहन्ति नद्यः। नद्यः आपगाः सरिताः किमर्थं वहन्ति लोके जगति भूमौ? परोपकारार्थम् एव वहन्ति, परोपकाराय वहन्ति, प्रवहन्ति। तेषां जलं किमर्थं? परोपकारार्थं भवति। परोपकाराय दुहन्ति गावः। गावः धेनवः किमर्थं दुहन्ति, क्षीरं यच्छन्ति? अन्येषां कृते पातुं। वयं सर्वे धेनोः अथवा गोः क्षीरं, गोक्षीरं पीत्वा एव वयम् एतादृशरूपेण स्मः इदानीम्। अतः गावः मातरः इव स्वीय अतीव स्वादिष्टं क्षीरं सर्वेभ्यः जनेभ्यः गावः यच्छन्ति। अतः गावः लोकस्य मातरः इति एका उक्तिः अस्ति। परोपकारम् अस्माकं जीवनलक्ष्यं भवेत्। अस्माकं शरीरं किमर्थं रचितं? भगवता किमर्थम् अस्माकं शरीरं निर्मितम् इत्युक्ते परोपकारार्थम् इदं शरीरं भवेत्। एनं विचारं भवन्तः मनसि स्थापयन्तु छात्राः। निस्वार्थपरजीवनेन विश्वहितचिन्तनेन च मानवः इहलोके गौरवं परलोके च सुखं प्राप्नोति। तर्हि यः निस्वार्थपरजीवनं यापयति, स्वार्थचिन्तनं न करोति, विश्वस्य हितचिन्तनमेव करोति, जगतः कल्याणमेव चिन्तयति, आलोचयति, सः न केवलम् इहलोके अस्मिन् लोके भूलोके गौरवं प्राप्नोति, किन्तु स्वर्गलोकेऽपि सः अतीव सुखम् अनुभवति, प्राप्नोति। अतः उत्तमकार्याणि, परहितचिन्तनकार्याणि सदापि करणीयानि। इहलोके परलोके च वयं सुखिनः भविष्यामः। दुष्टाचरणेन दुष्टजनानां सृष्टिः एव सम्भवति। ये जनाः दुष्टाचरणं कुर्वन्ति, दुष्कर्माणि कुर्वन्ति, दुष्टकार्याणि कुर्वन्ति, तेषाम् आचरणं दुष्टाचरणं भवति। दुष्टचिन्तनेन जनाः अपि दुष्टजनाः भवन्ति। दुष्टाचरणेन दुष्टजनानां सृष्टिः एव सम्भवति। यदि दुष्टकार्येण किं फलम् आगच्छति? दुष्टफलमेव आगच्छति। राष्ट्रस्य विश्वस्य च नाशः सम्भवति। राष्ट्रस्य विश्वस्य नाशः नाम न केवलं तस्य प्रदेशस्य, देशस्य, तस्य राष्ट्रस्य नाशः एव सम्भवति, विनाशः सम्भवति। सम्पूर्णदेशस्य, विश्वस्य, राष्ट्रस्य विनाशः दुष्टचिन्तनेन सम्भवति इति अत्र उक्तमस्ति। पुनश्च अस्याः स्थित्याः अवकाशः न देयः, कदापि न देयः। एतस्य पाठस्य लेखकस्य आशयः अस्ति, एतादृशस्थित्याः, कीदृशी स्थितिः नाम केवलं सर्वं दुष्टचिन्तनं, तादृशी स्थितिः कदापि न भवेत्। यः कोऽपि मानवः तथा दुष्टचिन्तनं न कुर्यात्, दुष्टाचरणं, दुष्टप्रवृत्तिं न कुर्यात्, तादृशस्य अवकाशः न देयः इति, अवसरः, समयः न देयः तादृश दुष्टकार्यस्य कृते इति एतस्य चिन्तनमस्ति। अतः सर्वे मिलित्वा हृदयेन उच्चैः वदामः। अतः वयं सर्वे मिलित्वा एकीभूय उच्चैः वयं सर्वे वदाम, उच्चैः घोषणां कुर्मः अथवा घोषणं कुर्मः उच्चैः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। विश्वे ये जनाः सन्ति ते सर्वेपि सुखिनः भवन्तु।
सर्वे सन्तु निरामयाः सर्वेऽपि जनाः दुःखरहिताः पीडारहिताः वेदनारहिताः भवन्तु निरामयाः भवन्तु कष्टरहिताः भवन्तु सर्वे भद्राणि पश्यन्तु ये ये जनाः जीवन्ति लोके सन्ति सर्वेषां कृते उत्तमचिन्तनं भवेत् उत्तमदर्शनं भवेत् सर्वे भद्राणि मङ्गलमयानि चित्राणि पश्यन्तु सर्वेपि मङ्गलकार्याणि चिन्तयन्तु सर्वे उत्तमानि चिन्तनानि वहन्तु सर्वे भद्राणि पश्यन्तु उत्तमविचारान् स्मरन्तु मा कश्चित् दुःखभाग् भवेत् यः कोऽपि जगति उत्पन्नः कोऽपि दुःखं न प्राप्नुयात् दुःखभाग् न भवेत् जनः इति अतीव उत्तमा प्रार्थना अत्र अस्ति। पश्यन्तु वसुधैव कुटुम्बकम् इति उदारभावनया वयम् आचराम। वयं सर्वे वसुधैव कुटुम्बकम् एषा भूमिः समस्ता भूमिः अस्माकम् एककुटुम्बम् अस्ति इति वयं तादृश्या भावनया जीवने व्यवहारं कुर्मः व्यवहारं करवाम येन अस्माकं जीवनं सार्थकं भवेत्। एतादृशभावनया यदि वयं व्यवहारं कुर्मः अस्माकं जीवनं सार्थकं सफलं च भवति अवश्यं भवति। ये स्वार्थचिन्तनेन जीवनं कुर्वन्ति तेषां जीवनं निष्फलं भवति विफलं भवति। अतः वयं सर्वे सज्जनाः भवामः सच्चिन्तनं कुर्मः राष्ट्रस्य हितम् इच्छामः पुनः वदामः सर्वे भवन्तु सुखिनः इति। धन्यवादः छात्राः। पाठं पुनः पुनः पठन्तु अत्र विद्यमानानां शब्दानां परिचयं प्राप्नुवन्तु अर्थं स्मरन्तु परीक्षार्थं सिद्धाः भवन्तु। धन्यवादः।